अथ द्वितीयोऽध्यायः। ॐ अयं देवाय जनमाने स्तोमो विप्रेभिरासया अकारिरत्नधातमः य इन्द्राय वचो युजा ततक्षुरमनसा हरी शमीभिर्यज्ञमाशता तक्षन्नासत्याभ्याम् परिज्मानं सुखं रथम् तक्षान्धेनुं सबर्दुघाम् युवानापितरा पुनः सत्यमन्तरारुजूयवाः ऋभवो वेष्ट्यक्रदा संवो मदासो अग्मतेन्द्रेण च मरुत्वता आदित्येभिश्च राजोभिः उतत्यञ्चमसन्नवन्त्वष्टृदेवस्य निष्कृतम् अकरत चतुरः पुनः तेनो रत्नानि धत्तनत्रिरासाप्तानि सुन्वते एकोमेकं सुषस्तिभिः अधारयन्तवह्नयो भोजन्त सुकृत्यया भागम् देवेषु यज्ञम् इहेन्द्राग्नी उपह्वयेतयोरित्स्तोम अमुष्मसि ता सोमौ सोमपातो मा ता यज्ञेषु प्रशंसतेन्द्राग्नी शुम्भता नरः ता गायत्रेषु गायता ता मित्रस्य प्रशस्तय इन्द्राग्नी ता हवामहे सोमपा सोमपीतये उग्रासन्ता हवामह उपेदं सवनं सुतम् इन्द्राग्नी एह गच्छताम् तामहान्ता सदस्पति इन्द्राग्नि रक्ष उपजतम् अप्रोडाः सन्त्वत्रिणाः तेन सत्येन जाग्रतमधिप्रचेतुने पदे इन्द्राग्नि शर्म यच्छतम् प्रातर्युजा विबोधयाश्विना वेह गच्छताम् अस्य सोमस्य पीतये यासुरथा रथीतमो भादेवादि विस्पृशा अश्विनाता हवामहे यावाङ्कशामधूमत्यश्विनासो नृतावती तया यज्ञं मीमिक्षदम् न हि वामस्ति दूरके यत्र रथेन गच्छथः अश्विनासो मिनो ग्रहम् हिरण्यपाणिमूतये सवितारं पौह्वये सचेत्ता देवतापदम् अपान्नपातमवसे सवितारं वस्तु हि तस्य व्रतान्युष्मसि विभक्तारं हवामहे वसोश्चित्रस्य राधो सः सवितारान्नृचक्षसम् सखाय आनुषीदत सवितास्तोम्योऽनुनाः दाता राधांसि शुम्भति अग्ने पत्नीर्यहावह देवानामुषतीरुपा त्वष्टारं सोमपीतये आग्ना अग्नयहावसे होत्रायविष्ठभारतीं वरूत्रीन्धिषणां वः अभिनो देवीरवसामः शर्मणा नृपत्नीः अच्छिन्नपत्रास्य चन्दाम् इहेन्द्राणीयमुपह्वये वरुणानीयं स्वस्तये अगनायीयं सोमपीतये महीद्यौः पृथिवी च न इमं यज्ञं मीमिक्षताम् पिपृतान्नो भरीमभिः तयोरिद्घृतवत्पयो विपरारिहन्ति धीतिभिः गन्धर्वस्य ध्रुवे पदे स्योना पृथिवी भवान् रक्षदा निवेशोनी यच्छानश्चर्मा सप्रथाः अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामाभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूहमस्य पांसुरे त्रीणि पदा विचक्रमे विष्णुरगोपा अदाभ्यः अतो धर्माणि धारयन्न विष्णोः करमाणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयाः दिवीव चक्षुरातोतम् तद्विप्रासो विपन्यवो जागृवांसः समिन्धते विष्णोर्यत्परमं पदम् तीव्राः सोमास आगह्याशीर्वन्दस्तु इमे वायोतान् प्रस्थितान् विवा उभा देवादि विस्पृशेन्द्रवायुः वामहे अस्य सोमस्य पीतये इन्द्रवायू मनोजुवा विप्राहवन्त ऊतये सहस्राक्षाधियस्पति मित्रं वयं हवामहे वरुणं सोमपीतये यज्ञानापूतदक्षसा ऋतेन या वृता वृधा वृतस्य ज्योतिषस्पति तामित्रावरुणा हुवे वरुणः प्राविता भुवन्मित्रो विश्वाभिरुतिभिः करोतान्नस्सुराधसः मरुत्वन्तं हवामह इन्द्रमा सोमपीतये सजूर्गणेन तृम्पतु। इन्द्रज्येष्ठामरुद्गणा देवासः पूषरातयः विश्वेमश्रुता हवम् हतवृत्रं सुदानव इन्द्रेण सहसायुजा मानो दुष्यं स ईशता विश्वान् देवान् हवामहे मरुतः सोमपीतये उग्राहि पृश्नीमातरः जयतामिव तन्यतुरमरुतामेति धृष्णुया यच्छुभं याथना नरः हस्काराद्विद्युतस्पर्यतो जाता अवन्तु नः मरुतो मृळयन्तु नः आपूषञ्चित्रबर्हिषमाघ्रोणे धरुणान्दिवः आजानष्टं यथा पशुम् पूषा राजानमाघ्रोणिरपगूढं गुहाहितम् अविन्दच्चित्रबर्हिषम् उतो समह्यमिन्दोभिष्यड्युक्तामनुशेषीधत गोभिर्यवन्न चर्कृषत अम्बयो यन्त्यध्वभिर्जामयो अध्वरीयताम् पृञ्चतीर्मधूनापयाः अमूर्या उपसूर्येयाभिरौ वासूर्यः सह तानो हिनवन्त्वध्वरम् अपो देवीरुपह्वये यत्र गावः पिबन्ति नः सिन्धुभ्यः करत्वं हविः अप्स्वान्तरमृतमप्सुभेषजमपामुतप्रशस्तये देवा भवत वाजिनाः अप्सु मे सोमो अब्रवीदन्तरविश्वानि भेषजा अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः आपः प्रणीतभेषजं वरूथन्तनवे मम ज्योक्च सूर्यान्दृशे इदमापः प्रवहत यत्किञ्च दुरितं मयि यद्वाहमाभिदुद्रोह यद्वा शेपौतानृतम् आपो अद्यानवचारिषं रसेन समागस्महि पयस्वानग्न आगहितं मा संसृज वर्चसा सम्मागने वर्चसा सृज सम्प्रजया समायुषा विद्युर्मे अस्य देवा इन्द्रो विद्यात्सह ऋषिभिः कस्य नूनं कौतमस्यामृतानां मनामहे चारुदेवस्य नाम को नो मह्या अदीतये पुनर्दात् पितरं च दृशेयं मातरं च अग्नैर्वयं प्रथमस्यामृतानां मनामहे चारुदेवस्य नाम स नो मह्या अदीतये पुनर्दात् पितरं च दृशेयं मातरं च अभित्वा देवसवितरीशानं वार्याणां सदा वन्भागमीमहे यश्चिद्धित इत्था भगश्च शमानः पुरानिदः अद्वेषो हस्तयोर्दधे भगभक्तस्य ते वयमुदशेम तवावसा मूर्धानो राय आरभे न हि ते क्षत्रन्न सहो न मन्युं वयश्च नामीपतयन्त आपुः नेमा आपो अनिमिषञ्चरन्तीरन एवातस्य प्रमिनन्त्यभ्वम् अबुध्ने राजा वरुणो वनस्योर्ध्वं स्तूपं ददते पूतदक्षः नीचीनास्थुरुपरि बुध्न एषामस्मे अन्तर्निहिताः केतवस्युः उरुं हि राजा वरुणश्चकार सूर्याय पन्थामन्वेत वा उ अपदे पादा प्रतिधातवे करुतापवक्ता हृदया विधश्चित शतन्ते राजन्भिषजः सहस्रमुर्वीगभीरासुमतिष्ठे अस्तु बाधस्व दूरे निरृतिं पराजैः कृतञ्चिदेनः प्रमुमुग्ध्यस्मत अमीय रक्षानिहीतासौच्चानक्तन्ददृश्रे कुहचिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विचाकशच्चन्द्रमानक्तमेति तत्तवायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेळमान वरुणे हवोध्युरुषं समान आयुः प्रमोषीः तदिन्नक्तं तद्दिवामह्यमाहुस्तदयङ्केतो हृदा विचष्टे शुनश्शेपोऽयमवहद्गृभीतस्सो अस्मान् राजा वरुणो मोक्तु शुनश्शेपो ह्यवहद्गृभीतस्त्रेष्यवादित्यन्द्रोपदेशु बद्धः अवैनं राजा वरुणः सृज्याद्विद्वामदब्धो विमोमोक्तु पाशान अवते हेळो वरुणनमोभिरवयज्ञेभिरीमहे हविर्भिः क्षयान्नस्मभ्यमसुरप्रचेता राजन्नेनांसि शिश्रथः कृतानि उदुत्तमं वरुणपाशमस्मदवाधमं विमध्यमं श्रोथायाम् अथा वयमादित्यव्रते तवानागसो अदीतये स्याम यच्चिद्धिते विशो यथा प्रदेव वरुणव्रतम् मिनीमसिद्य विद्यवि मानो वधाय हत्नवे जिषीणानस्य रीरथः माहृणानस्य मन्यवे विमृळीकाय ते मनोरथीरश्वन्न सन्दीदम् गीर्भिरवरुणसीमहि पराहि मे विमन्यवः पतन्ति वस्य इष्टये वयो नवसतीयुरुपा। कदाक्षतरश्रियन्नरमावरुणङ्गरामहे मृळीकायोरुचक्षसं तदित्समानमाशाते वेनन्तानप्रयच्छदः धृतव्रताय दाशुषे वेदायो वीनां पदमन्तरिक्षेण पततां वेदो नावः वेदमासो धृतव्रतो प्रजावतः वेदाय उपजायते वेदवातस्य वर्तनिमुरोरर्ष्वस्य बृहतः वेदाये अध्यासते निशोसादधृतव्रतो वरुणः पस्त्या स्वा साम्राज्याय सुक्रतुः अतो विश्वान्यद्भूता चिकित्वाम् अभिपश्यति कृतानि याचकर्त्वा स नो विश्वाः सुक्रतुरादित्यः सुपथा करत प्रण आयुंषितारिषत बिभ्रद्राभिं हिरण्ययं वरुणो वस्तनिर्णिजं परिस्पशो निषेदिरे नयन् दिप्सन्ति दिप्सवो न द्रुहाणो जनानां न दैवमभिमातयः उतयो मानुषेष्वायशश्चक्रयसाम्या अस्माकमुदरेष्वा परामेयन्ति हितयो गावो न गव्यूतिरनु इच्छन्तीरुरुचक्षोऽसम् सन्नुवोचावहे पुनर्यतो मे मध्वाभ्रूतं होते वक्षदोसे प्रियं दर्शन्नु विश्वदर्शतं दर्शं रथमधिक्षमि एताजूषत मे गिराः इमं मे वर्णश्रुति हवमद्या च मृळया त्वामावस्युराचोके त्वं विश्वस्य मेधिरदिवश्च गुमश्च राजसि सयामानि प्रतिश्रुधि उदुत्तमं मोमुग्धिनो विपाशं मध्यमञ्च्रुता अवाधमाने जीवसे वसिष्वाहिमीयेध्यवस्त्राण्यूर्जाम्बते सेमन्नो अध्वरं निनो होतावरेण्यः सदाय विष्ठमनमाभिः अग्ने दिवित्मतावचाः आहिष्मासु नवे पिता प्रियजत्यापये सखा सख्ये वरेण्यः आनो बर्हिरिषादसो वरुणो मित्रो अरीयमा सीदन्तु मनुषो यथा पूर्व्यहोतरस्य नो मन्दस्व सख्यस्य च इमा उशुश्रुधि गिराः यच्चिद्धिशश्वतातना देवं देवं यजामहे त्वे इद्धूयते हविः प्रियो नो अस्तु विश्पतिर्होता मन्द्रो वरेण्यः प्रिया स्वग्नयो वयं स्वग्नयो हि वार्यन् देवासो दधिरे च नः स्वग्नयो मनामहे अथा न उभयेषाममृतमर्त्यानां मिथः सन्तु प्रशस्तयः विश्वेभिरग्ने अग्निभिरिमं यज्ञमिदं वचाः चनोधाः सहसो यहो अश्वन्नत्वावारवन्तं वन्दध्याग्निन्नमोभिः सम्राजन्तमध्वराणां सखानः पृथुप्रकामासु सेवाः मीढ्वामस्माकं बभूयात् स नो दूराच्चासाच्च निमर्त्यादखायोः पाहि सदमिति विश्वायुः इममूषु त्वमस्माकं सनिङ्गायत्र नव्यांसम् अग्ने देवेषु प्रवोचः आनो भज परमेष्वावाजेषु मध्यमेषु शिक्षावस्वो अन्तमस्य विभक्तासि चित्रभानौ सिन्धोरूर्मा उपाक सद्योदाशुषे क्षरसि यमग्ने पृत्सुमर्त्यमवावाजेषु यञ्जुनाः सयन्ताशश्वतीर्षाः न कीरस्य सहन्त्यपर्येदाकयस्य चित् वाजोऽस्ति श्रवाय्याः स वाजं विश्वचर्षणिरर्वद्भिरस्तु तरुता विप्रेभिरस्तु सनीता जराबोधतद्विविड्ढिविषे विषयज्ञाय स्तोमं रुद्राय दृशीकं स नो महा अनिमानो धूमकेतुः पुरुश्चन्द्रः धिये वाजाय हिनवतु सरैवां इव विश्पतिर्दैव्यः केतुशृणोतु नः उक्थैरग्निर्बृहद्भानुः नमो महद्भ्यो नमो अर्भकेभ्यो नमो युवभ्यो नमो आशिनेभ्यः यजाम देवान्यदि शक्नवाममाज्याय सस्यं समावृक्षदेवाः यत्र ग्रावा पृथुबुध्न ऊर्ध्वो भवति सोतो वे उलूखलसुदानामवेद्विन्द्रजलकुलः यत्र द्वावीव जघनाधिशवण्याकृता। उलूखलसुता नाम वेद्विन्द्रजलगुलः यत्र नार्यपच्यवमुपच्यवञ्च शिक्षते। उलूखलसुता नाम वेद्विन्द्रजलगुलः यत्र मन्थां विबध्नते रश्मीन् यमीतवा इव। उलूखलसुता नाम वेद्विन्द्रजलगुलः यच्चिद्धित्वं गृहे गृह उलूखलकयुज्यसे इह द्युमत्तमं वदजयतामि बन्धुभिः। उत स्म ते वनस्पते वातो विवात्यगरमित अथो इन्द्राय पातवे सुनु सोमामुलूखला आयजीवारसातो माताह्यूच्चावीजर्भृतः हरीवान्धांसि वप्सता तानो अद्य वनस्पतीर्ष्वावृष्वेभिः सोतृभिः इन्द्राय मधुमत्सुतम् उच्छिष्टञ्चमवोर्भरसोमं पवित्र आसृजा निधेहि गोरधित्वचि यच्चिद्धि सत्यसोमपा अनाशस्ता इव स्मसि आतून इन्द्रशंसयगोष्वश्वेषु शुभ्रीषु सहस्रेषु दुवीमघा क्षिप्रिन्वाजानाम्बते शचीवस्तवोदंसना आतून इन्द्रशंसयगोष्वश्वेषु शुभ्रीषु सहस्रेषु दुवीमघा निष्वापयामिथूदृशा सस्तामबुध्यमाने आतून इन्द्रशंसयगोष्वश्वेषु शुभ्रीषु सहस्रेषु दुवीमघा ससन्तुत्यारातयो बोधन्तु शूररातयाः आतून इन्द्रशंसयगोष्वश्वेषु शुभ्रीषु सहस्रेषु दुवीमघा समिन्द्रगर्दभं पापयामुया आतून इन्द्रशंसयगोष्वश्वेषु शुभ्रीषु सहस्रेषु दुवीमघा पताति कुण्ड्रुणाच्या दूरं वातो वनादधि आतून इन्द्रशंसयगोष्वश्वेषु शुभ्रीषु सहस्रेषु दुवीमघा सर्वं परिक्रोशं जहिरम्भया कृकदाश्वम् आतून इन्द्रशंसयगोष्वश्वेषु शुभ्रीषु सहस्रेषु दुवीमघा आव इन्द्रं ग्रीवीं यथा वाजयन्तश्च तक्रोतुम् मंहिष्ठं सिञ्च इन्दुभिः शतं वायशुचीनां सहस्रं वा समाशिराम् एदूनिं नन्नरीयते संयनमदाय शुष्मिण एनाह्यस्योदरे समुद्रो नव्यचोदधे अयमूते समतसि कपोतो इव गर्भधिं वचस्तच्चिन्न ओहसे स्तोत्रं राधानाम्बते गिरवाहो वीरयस्य ते विभूतिरस्तु सूनृता ऊर्ध्वस्तिष्ठानौतयेऽस्मिन् वाजे शतक्रतो समन्येषु ब्रवावहै योगे योगे तव स्तरं वाजे वाजे हवामहे सखाय इन्द्रमूतये आखागमद्यतिश्रवत्सहस्रिणीभिरुतिभिः वाजेभिरुपनो हवम् अनुप्रत्नस्य उकसो हुवेतु विप्रतिन्नरम् यन्ते पूर्वं पिता हुवे तन्त्वा वयं विश्ववाराशास्महे पुरुहूता सखेव सोजरतृभ्याः अस्माकं क्षिप्रिणीनां सोमपावनां सखे वज्रेन्सखीनां तथा तदस्तु सोमपाः सखे वज्रिन् तथा गृणु यथा तौष्मसीष्टये रेवतीर्नः सधमाद इन्द्रे सन्तु तु विवाजाः क्षुमन्तो याभिर्मदेम आखत्वा वान्त्मनाप्तस्तोतृभ्यो धृष्णवियानः ऋणो रक्षन्न चक्रयोः आयद्दुवश्च तक्रतवाकामञ्जलितॄणाम् ऋणो रक्षन्न शचीभिः शश्वदिन्द्रः पोपुरूथद्भिर्जिगायनानदद्भिश्चाश्वसद्भिर्धनानि स नो हिरण्यरथन्दंसनावान्सनः सनितासनये सनोदात् आश्विनावश्वावत्येषायातं शवीरया गोमद्दस्रा हिरण्यवत समानयोजनो हि वामरथो दस्रावमर्त्यः समुद्रे अश्विने योते न्याघ्न्यस्य मूर्धनि चक्रं रथस्य ये मधुः परिद्यामन्यदीयते कस्त उषः कथप्रिये भुजे मरतो अमर्त्ये कन्नक्षसे विभावरि वयं हिते अमन्मह्यान्तादापराकात् अश्वेन चित्रे अरुषि त्वन्त्येभिरागहि वाजेभिर्दुहितर्दिवः अस्मै रयिन्निधारय त्वमग्ने प्रथमो अङ्गीरार्षिर्देवो देवानामभवः शिवः सखा तव व्रते कवयो विद्मनापसो जायन्दमरुतो भ्राजदृष्टयः त्वमग्ने प्रथमोऽङ्गीरस्तमः कविर्देवानां परिभूषसि व्रतम् विभुर्विश्वस्मै भुवनाय मे धीरो द्विमाताशयोः कतिधाचिदायवे त्वमग्ने प्रथमो मातरिश्वनाविर्भव सुक्रतूया विवस्वते अरे जेतां रोदसी होतृवूर्ये सघनोर्भारमयजो महोवसो त्वमग्ने मनवेद्यामवाशयः पुरूरवसे सुकृते सुकृत्तरः श्वात्रेण यत्पित्रोर्मुच्यसे पर्यात्वा पूर्वमनयन्नापरं पुनः त्वमग्ने वृषभः पुष्टिवर्धो न उद्योतसृजे भवसि श्रवाय्याः य आहूतिं परिवेदावषट्कृतिमेकायुरग्रे विश आविवाससि त्वमग्ने वृजिनवर्तनिन्दरं सक्मन् पिपर्षि विदथे विचर्षणे यशूरसातापरीतकमीयधने दभ्रेभिश्चित्समृताहंसि भूयसः त्वन्तमग्ने अमृतत्व उत्तमे मर्तन् दधासि श्रवसे दिवे दिवे यस्तातृषाण उभयाय जन्मनेमयः कृणोषि प्रय आच सूरये त्वन्नो अग्ने सनये धनानां यशसां कृणुहि स्तवानः हृद्श्यामकरमापसानवेन देवैर्द्या वा पृथिवी प्रावतन्नः त्वन्नो अग्ने पित्रोरुपस्थ आदेवो देवेष्वनवद्यजागृविः तनुकृद्बोधिप्रमतिश्चकारवे त्वं कल्याणवसु विश्वमोपीशे त्वमग्ने प्रमतिस्त्वं पितासीनस्त्वं वयस्कृत्तवो रामयो वयं सन्त्वारायश्यतिनः संसहस्रिणः सुवीरं यन्दिव्रतपामदाभ्य त्वामग्ने प्रथममायुमायवे देवा अकृण्वन्नहूषस्य विष्पतिम् इडामकृण्वन्मनुषस्य शासनीं पितुर्यत्पुत्रो मम कस्य जायते त्वन्नो अग्ने तवो देववायुभिरमघो नो रक्षतन्वश्च वन्द्या त्रातातोकस्य तनये गवामस्य निमेषं रक्षमाणस्तवौरते त्वमग्ने यज्ञवेपायुरन्तरो निषङ्गाय चतुरक्षैध्यसे यो रातः व्योवृकाय धायसे कीरेश्चिन्मन्त्रं मनसा वनोषितम् त्वमग्न उरुशंसाय वाघते स्पार्हं यद्रैकणः परमं वनोषितत आध्रस्य चित्प्रमातिरुच्यसे पिता प्रपाकंशासि प्रदिशो विदुष्टरः त्वमग्ने प्रयोत दक्षिणं नरं वरमेव स्यूतं परीपासि विश्वताः स्वादुक्षदमायो वसतौ स्यो न कृज्जीवयाजं यरते सोपमादिवः इमामग्ने शरणिं मीमृशो न इममध्वानं यमगामदूरात् आपिः पिता प्रमादिः सोम्यानां भ्रमीरस्य ऋषिकृन्मरत्यानां मनुष्वदगने अङ्गिरस्वदङ्गिरो ययाति वत्सदने पूर्ववच्छूचे अच्छयाह्यावहादैव्यञ्जनमासादय बर्हिषि यक्षी च प्रियम् एतेनाग्ने ब्रह्मणा वावृधस्व शक्ती वायत्ते चक्रमाविदा वा उत प्रणेष्यभिवस्यो अस्मान्सन्नस्रजसुमत्या इन्द्रस्य नु वीर्याणि प्रवोचं यानि चकार प्रथमानि वज्री अहन्न हिमनवपस्ततरदप्रवक्षणाभिनत्पर्वतानाम् अहन्न हिं पर्वते शिश्रियाणन्त्वष्टास्मै वज्रं स्वरीयन्ततक्षा वाश्रा इव धेनवस्यन्दमाना अन्यः समुद्रमवजग्मुरापाः वृषायमाणो वृणीत सोमन्त्रिकद्रुकेषु बिभत्सु तस्य आसायकं मघवा दत्तवज्रमहन्नेनं प्रथमजामहीनां यदिन्द्राहन् प्रथमजामहीनामान्मायिनाममीनाः प्रोतमायाः आत्सूर्यञ्जनयन्द्यामुषासन्तादीत्ना शत्रुन्न किला विवित्से अहन्न वृत्रं वृत्रतरं यं समिन्द्रो वज्रेण महतावधेन स्कन्धांसीव कुलीशेना विवृक्णाहिष्यजत उपपृथिव्याः अयोध्येव दुर्मद आहिजुह्वे महावीरन्तु विबाधमृजीषम् नातारीदस्य समरोतिं वधानां संवृजानाः पिबिष इन्द्र शत्रुः अपादहस्तो पृतन्यदिन्द्रमास्य वज्रमथिसानौ जघाना वृष्णो वध्रिः प्रतिमानं बुभूषन् पुरतरा वृत्रो दिव्यस्तः नदन्न भिन्नममुयाशयानं मनोरुहाण अतीयन्त्यापाः याश्चिद्वृत्रो महिना पर्यतिष्ठत्तासामहिः पत्सुतशीर्बभूव नीचावया भवद्वृत्रपुत्रेन्द्रो अस्या अववधरजभारा उत्तरासूरधरः पुत्रासीद्दानुष्यये सह वत्सानधेनुः अतिष्ठन्तीनां निवेशनानां काष्ठानां मध्ये निहितं शरीरं वृत्रस्य निण्यं विचरन्त्यापो दीर्घन्तम आशयदिन्द्रो शत्रुः दासपत्नीरही गोपा तिष्ठन्निरुद्धा आपः पणिनेव गावाः अपाम्बिलमपि हितं यदासीद् वृत्रञ्जघनवाम् अपतद्ववारा अश्व्यो वारो अभवस्तदिन्द्रसृगे यत्तवा प्रत्यहन् देव एकाः अजयोगा अजयशूरसममवाश्रयस्तरतवे सप्तसिन्धून। नास्मै विद्युन्नतान्यतुःशीषेधनयाम्यहमकीरध्रादुनिञ्च इन्द्रश्च यद्यूयुधाते अहिश्चोदाबरीभ्यो मघवा विजिज्ञे अहेर्यातारङ्कमपश्य इन्द्रहृदि यत्ते जघ्नुषोऽभीरगच्छत न वचयन्नवतिञ्च स्रवन्तीश्येनो न भीतो अतरोरजांसि इन्द्रो यातो वसितस्य राजा शमस्य च शृङ्गिणो वज्रबाहुः सेदुराराक्षेति चर्षणीनामरान्ननेमिः परिता बभूव। द्वितीयोऽध्यायः समाप्तः।